अथ गुरुवन्दनम्। शङ्कारूपेण मच्चित्तम् पङ्कीकृतमभूद्यया किङ्करीयस्य सा माया शङ्कराचार्यमाश्रये। प्रह्लादवरदो देवो यो नृसिंहः परो हरिः नृसिंहोपासकं नित्यं तन्नृसिंहगुरुं भजे। श्रीसच्चिदानन्दशिवाभिनव्य नृसिंहभारत्यभिधान्यतीन्द्रान् विद्यानिधीन् मन्त्रनिधीन् सदात्मनिष्ठान् भजे मानवशम्भुरूपान्। सदात्मध्याननिरतम् विषयेभ्यः पराङ्मुखम् नौमि शास्त्रेषु निष्णातम् चन्द्रशेखरभारतीम्। विवेकिनं महाप्रज्ञम् धैर्यौदार्यक्षमानिधिम् सदाभिनवपूर्वन्तम् विद्यातीर्थगुरुं भजे। अज्ञानाञ्जाह्नवीतीर्थम् विद्यातीर्थं विवेकिनाम् सर्वेषां सुखदं तीर्थं भारतीतीर्थमाश्रये। विद्याविनयसम्पन्नं वीतरागं विवेकिनम् वन्दे वेदान्ततत्त्वज्ञं विधुशेखरभारतीम्। श्रीमत्परमहंसपरिव्राजकाचार्यवर्या पदवाक्यप्रमाणपारवारवारेण यमनियमासनप्राणायामप्रत्याहारधारणसमाध्यष्टाङ्गयोगानुष्ठाननिष्ठा तपश्चक्रवर्ती अनाद्यविच्छिन्न श्रीशङ्कराचार्यगुरुपरम्परा श्रीगुरुभ्यो नमः। हरिः ओम्। न वैतान्यहानि भवन्ति न वै सुवर्गालोकाः यदेतान्यहान्युपयन्ति नवस्वेव तत्सु वर्गेषु लोकेषु सत्रिणः प्रतिष्ठन्तो यन्ति
अग्निष्टोमाः परः सामानः काल्या इत्याहुः अग्निष्टोमसंविदः सुवर्गो लोक इति द्वादशाग्निष्टोमस्य स्तोत्राणि द्वादशमासाः संवत्सरः तत्तन्नसूक्ष्यम् उक्थ्या एव सप्तदशाः परः सामानः कार्याः पशवो वा उक्थानि पशूनामवरुध्ये विश्वजितभिजामग्निष्टोमौ उक्थ्याः सप्तदशाः परः सामानः ते सर्गस्तुता विराजमपि सम्पद्यन्ते द्वे चर्चावतिरिच्येते एकयागौरतिरिक्तः एकयायुरूनः सुवर्गो वै लोको ज्योतिः ओर्विराट् स्वर्गमेव तेन लोकमपि जगन्ति यत्परगुम् राथन्तरम् तत्प्रथमेऽहम् कार्यम् बृहद्वितीये वैरूपम् तृतीये वैराजम् चतुर्थे शार्परम् पञ्चमे दैवतगुम् षष्ठे तदपृष्ठेभ्यो नयन्ति सन्तनय एते ग्रहा गृह्यन्ते अधिग्राह्याः परः सामसु इमानेवैतैर्लोकान् सन्तन्वन्ति मिथुना एते ग्रहा गृह्यन्ते अधिग्राह्याः परः सामसु मिथुनमेव तैर्यजमाना अवरुन्धते बृहत्पृष्ठम् भवति बृहद्वै सुवर्गो लोकः बृहदैव सुवर्गम् लोकयन्ति त्रयस्त्रिपुंशिनामसामा माध्यन्तिमे पवमाने भवति त्रयस्त्रिपुंशद्वै देवताः देवता एवावरुन्धते एवा इतः पराञ्चकम् संवत्सरमुपयन्ति न हैनन्ते स्वस्ति समश्नुवते अथजेमृतोर्वाञ्चमुपयन्ति ते हैनग्रः स्वस्ति समश्नुवते एतद्वा अमृतोर्वाञ्चमुपयन्ति यदेवम् यो हखल्वाव प्रजापतिः स उवेवेन्द्रः तदुदेवेभ्यो नयन्ति सन्ततिर्वा एते ग्रहाः यत्परः सामानः विशोभान्दिवाकीर्त्यम् यथा शालादी पक्षसी एवकम् संवत्सरस्य पक्षसी यदेतेन गृह्येरन्न विशोची संवत्सरस्य पक्षसी व्यवस्रपुंसे जाता आर्तिमार्च्छेयुः यदेते गृह्यन्ते यथा शालादी पक्षसी मध्यमम् वपुंसमपि समागच्छति एवम् संवत्सरस्य पक्षसेदिवाकीर्त्यमपि सन्तन्वन्ति नार्तिमार्च्छन्ति एकविपुंशमहद्भवति शुक्राग्राग्रहा गृह्यन्ते प्रत्युत्तब्धीसयत्वाय सौर्य एतदः पशुरा लभ्यते सौर्योऽधिग्राह्यो गृह्यते अहरेव रूपेण समर्थयन्ति अथो अह्न एवैष परिह्रियते सप्तैतदहरतिग्राह्या गृह्यन्ते सप्त वैशीर्षण्याः प्राणाः असावादित्यः शिरः प्रजानाम् शीर्षन्नेव प्रजानाम् प्राणान् दधाति तस्मात् सप्तशीर्षन् प्राणाः इन्द्रवृत्रकम् हत्वा असुरान् पराभाव्य स इमान् लोकानभ्यजयत् तस्यासौ लोको न भिजित आसीत् तम् विश्वकर्मा भूत्वाभ्यजयत् यद्वै ईश्वकर्मणो गृह्यते स्वर्गस्य लोकस्याभिजित्यै प्रवा एते स्माल्लोकाच्यवन्ते ये वै ईश्वकर्मणम् गृह्णते आदित्यश्वो गृह्यते इयम् वा अदितिः अस्यामेव प्रतितिष्ठन्ति अन्योऽन्यो गृह्येते विश्वान्येवान्येन कर्माणि कुर्वाणायन्ति अस्यामन्येन प्रतितिष्ठन्ति तावापरार्धात् संवत्सरस्यान्योऽन्यो गृह्येते तावुभौ सह महाव्रते गृह्येते यज्ञस्यैवान्तम् गत्वा उभयोर्लोकयोः प्रतितिष्ठन्ति अर्घ्यमुक्थम् भवति अन्नाद्यस्यावरुद्ध्यै एकविपुंस एष भवति एतेन वै देवा एकविपुंशेन आदित्यमित उत्तमकम् सुवर्गम् लोकमारोहयन् स वा एष इत एकविपुंशः तस्य दशावस्तादहानि दशपरस्तात् स वा एष विराज्युभयतः प्रतिष्ठितः
विराजिहि वा एष उभयतः प्रतिष्ठितः तस्मादन्तरेमौ लोकौ यन् सर्वेषु सुवर्गेषु लोकेष्वभितपन्नेति देवा वा आदित्यस्य सुवर्गस्य लोकस्य पराचोतिपादादभिभयुः कञ्छन्दोभिरतृगम् हन्धृत्यैः देवा वा आदित्यस्य सुवर्गस्य लोकस्य अवाचोपपादादभिभयुः तम् पञ्चभिरश्मिभिरुदमयन् तस्मादेकविपुंशेऽहम् पञ्चदिवाकीर्त्यानि क्रियन्ते रश्मयो वै दिवाकीर्त्यानि एकायत्रे एकायत्रीसूत्तरयोः पवमानयोः महादिवाकीर्तिबुंहोतः पृष्ठम् विकर्णम् ब्रह्मसामम् भासोऽग्निष्टोमः अथैतानि पराणि परैर् वै देवा आदित्यकम् सुवर्गम् लोकमपारयन् यदपारयन् तत्पराणाम् परत्वम् पारयन्तेनम् पराणि य एवम् वेद अथैतानि स्पराणि स्वरैर्वै देवा आदित्यकम् सुवर्गम् लोकमस्पारयन् यदस्पारयन् तत्स्पराणागस्परत्वम् स्पारयन्तेनग्स्पराणि य एवम् वेद अप्रतिष्ठाम् वा एते गच्छन्ति एषाकम् संवत्सरेणाप्तेथा एकादशिन्याप्यते वैष्णवम् वा मनमालभन्ते यज्ञो वै विष्णुः यज्ञमेवालभन्ते प्रतिष्ठित्यै ऐन्द्राज्ञमालभन्ते इन्द्राग्नी वै देवानामयाजयामानु ये एव देवते अयाजयाम्नि ते एवालभन्ते वैश्वदेवमालभन्ते देवता एवावरुन्धते या वा पृथिव्याम् धेनुमालभन्ते या वा पृथिव्योरेव प्रतिष्ठन्ति वायव्यम् वत्समालभन्ते वायुरेवैभ्यो यथा यतनाद्देवता अवरुन्धे आदित्यामपिम् वशामालभन्ते इयम् वा अदितिः अस्यामेव प्रतिष्ठन्ति मैत्रा वरुणीमालभन्ते मित्रेणैव यज्ञस्य स्विष्टकम् शमयन्ति वरुणेन दुरिष्टम् प्राजापत्यन्तो परम् महाव्रत आलभन्ते प्राजापत्योऽधिग्राह्यो गृह्यते अहरेव रूपेण समर्थयन्ति अथो अह्न एवैष बलिक्रियते आग्नेयमालभन्ते प्रतिप्रज्ञात्यै अथ वेत्त्वादवादेते पूर्वैर्मासैरवरुन्धते यदेते गव्याः पशव आलभ्यन्ते उभयेषाम् पशूनामवरुद्ध्यै यदतिरिक्तामेकादशिनीमालभेरन् अप्रियम् भ्रातृव्यमभ्यतिरिच्येत यद्वौ द्वौ पशो समस्येयुः कनीय आयः कुर्वीरन् यदेते ब्राह्मणवन्तः पशव आलभ्यन्ते नाप्रियम् भ्रातृव्यमभ्यतिरिच्यते न कनीय आयः कुर्वते प्रजापतिः प्रजाः सृष्ट्वा वृत्तोषयत् तम् देवा भूतानागुम्रसन्तेजः संहृत्य येनैनमभिषज्यन् महानववर्तीति तन्महाभृतस्य महाभृतत्वम् महद्भृतमिति तन्महाभृतस्य महाभृतत्वम् महतो भृतमिति तन्महाभृतस्य महाभृतत्वम् पञ्चविंशस्तोमो भवति चतुर्विंशत्यर्धमासः संवत्सरः यद्वा एकस्मिन् संवत्सरे यत्प्राजायत तदन्नम् पञ्चविंशमभवत् मध्यतः क्रियते मध्यतो ह्यन्नमशितम् धिनोति अथो मध्यत एव प्रजानामूर्धीयते अथ यद्वा इदमन्तरः क्रियते तस्मादन्ते प्रजाः समेधन्ते अन्ततः क्रियते प्रजननादीव त्रिवृक्षिरो भवति एधाधीरगुंशिखरः लोभशरीरस्थी पराजास्तुवन्ति तस्मात् तत्सदृगेव न मेद्यतो न मेद्यति न गृह्यतो न गृह्यति पञ्चदशोऽन्यः पक्षो भवति सप्तदशोऽन्यः तस्माद्वयागस्यन्यतरमर्धमपि पर्यावर्तन्ते अन्यतरतो हि तद्गरीयः क्रियते पञ्चविंश आत्मा भवति तस्मान्मध्यतः पशवो वरिष्ठाः एकविंशम् वृक्षम् विपदासुस्तुवन्ति प्रतिष्ठित्यै सर्वेण सह स्तुवन्ति सर्वेण ह्यात्मनात्मन्वी सहोत्पतन्ति एकैकामुच्छिपुंसन्ति आत्मन्नह्यङ्गानि बद्धानि न वा एतेन सर्वः पुरुषः यदि दलितो लोपानि जतो नखान्
परिमादः क्रियन्ते आग्नेपतेन प्रत्युप्यन्ते औदुम्बरस्तल्पो भवति ऊर्ध्वा अन्नमुदुम्बरः ऊर्ज एवान्नाद्यस्यावरुध्ये यस्य तल्पसद्यमनभिजितर्गः स्यात् स देवानागुंसाम् रक्षे तल्पसद्यमभिजयानीति तल्पमारुह्योद्गारेण तल्पसद्यमेवाभिजयति यस्य तल्पसद्यमभिजितर्गः स्यात् स देवानागुंसाम् रक्षे तल्पसद्यम् मा पराजयशीति तल्पमारुह्योद्गारेण तल्पसद्यम् पराजयते क्लेङ्खेशपुंसति महो वै क्लेङ्खः महस एवान्नाद्यस्यावरुध्यै देवासुराः संयत्ता आसन् आदित्ये व्यागच्छन्त तम् देवाः समजयन् ब्राह्मणश्च शूद्रश्च धर्मकर्ते व्यागच्छेते दैव्यो वै वर्णो ब्राह्मणः असुर्यः शूद्रः इमे रात्सुरिमे च बोधमक्रन्नित्यन्यतरो ब्रूयात् इममुद्वासीकारिण इमे दुर्बोधमक्रन्नित्यन्यतरः यदेवैषाकम् सुकृतैयाराद्धिः तदन्यतरोऽभिश्रीणाभि यदेवैषान्नुष्कृतैयाराद्धिः तदन्यतरोपहन्ति ब्राह्मणः सञ्जयति अमुमेवादित्यम् भ्रातृव्यस्य संविन्दन्ते हरिः ओम् श्रीगुरुभ्यो नमः हरिः ओम् प्राणो रक्षति विश्वमेतत् तिर्यो भूत्पापभूता बहूनि स इत्सर्वम् व्यानशे यो देवो देवेषु विभोरन्तः आवृतोदाक्षेत्रियद्धगद्वृषाः तमित्प्राणम् मनसोपशिक्षत अग्रम् देवानामिदमत्तु नो हविः मनसश्चित्तेतम् भूतम् भव्यम् च गुप्यते अर्धिदेवेष्वग्र्यम् आनयेतु पुनश्चरम् सह देवैरिवकुम्भवम् मनः श्रेयसि श्रेयसि कर्मण यज्ञपतिम् दधत् विशदाम् देवागिजगम् हविः विराट्देवी पुरोहिता अव्यवाणलपागिनी यया रूपाणि बहुधा वदन्ति एषा पुंसि देवाः परमे दरिद्रे सा नो विराडनमस्फुरन्ति वाग्देवी जुषतामिदगम् हविः चक्षुर्देवानाम् ज्योतिरमृतेऽन्यक्तम् अस्य विज्ञानाय बहुधा निधीयते तस्य सुम्नमश्रीमहि मानो हासीद्विचक्षणम् आयुरिन्दः प्रतीर्यताम् अनन्धाश्चक्षुषा वयम् जीवाज्योतिरश्रीमहि सुवर्ज्योतिरुतामृतम् श्रोत्रेण भद्रमुदशृण्वन्ति सत्यम् श्रोत्रेण वाचम् बहुतोद्यमानाम् श्रोत्रेण मोदश्च महश्च श्रूयते श्रोत्रेण सर्वादिश आशृणोमि येन प्राच्या उपदक्षिणा प्रतीच्यै दिश शृण्वन्त्युत्तरात् तविच्छ्रोत्रम् बहुतोद्यमानम् अरान्ननेमिः परिसर्वम् बभूव उदेहि वाजिन्यो अस्य प्सन्तः इदगम् राष्ट्रमाविशसोऽमृतावत् यो लोहितो विश्वमिदम् जजान स नो राष्ट्रेषु सुधिताम् दधातु रोहकम् रोहकम् रोहित आरुरोह प्रजाभिर्वृद्धिम् जनुषामुपस्थम् ताभिः सकम् लब्धो अविदक्षडुर्वीः गातुम् प्रपश्यन्निह राष्ट्रमाः आहार्षेद्राष्ट्रमिह रोहितः पृथोऽव्यास्तभयन्नो अस्तु अस्मभ्यम् द्यावा पृथिवी चक्वरीभिः राष्ट्रम् दुहाथामिह रेवतीभिः विमर्षरोहितो विश्वरूपः समाचक्राणः प्ररुहोरुहश्च दिवम् गत्वाय महता महिम्ना विनो राष्ट्रमुदत्वपयसा स्वेन यास्ते विषस्तपसा सम्बभूवुः गायत्रम् वत्समनुदास्त आकुः तास्त्वापि सन्तु महसा स्वेन सम्माता पुत्रो अभ्येतु रोहितः यूयमुग्रामरुतः पृष्णिमातरः इन्द्रेण सजुता प्रवृणीत शत्रून् आवो रोहितो अशृणोदभिर्यवः त्रिसप्तासो मरुतः स्वादु सम्मुदः रोहितोऽद्यावा पृथिवी च दान तस्मिद्गस्तन्तम् परमेष्ठीतदान तस्मिन् शिश्रिरे अजैकपाद अदृकम् हद्यावा पृथिवी बलेन रोहितोऽद्यावा पृथिवी अदृकम् हद तेन सुवस्तभिदम् तेन नाकः सो अन्तरिक्षे रजसो विमानः तेन देवाः सुवरम् कविन्दन् सुषेवन्ता भानवो दीदिवागुंसम् स
समग्रासो जुह्वो जातवेदः उक्षम् जित्वा वाजिनमाधृतेन स्वपुंसमग्ने युवसे भोजनानि अग्ने षड्ढमहते सौभगाय कवर्जुम्नान्युत्तमानि सन्तो सन्दात्प्रत्यगुम् सुयममाकृणुष्व शत्रो यतामभितिष्ठामः पुंसि पुनर्न इन्द्रो मघवा ददातु धनानि शक्रो धन्यः सुराधाः अर्वाचीनम् कृणुताम् याचितो मनः सृष्टीनो अस्य हविषो जुषाणः यानि नो जिनम् धनानि जहर्थशोरमन्युनाः इन्द्रानुविन्दनस्तानि अनेन हविषा पुनः इन्द्र आशाभ्यः परि सर्वाभ्यो भयङ्करत् जेता शत्रूरनिः आगोत्वा कामानित्वा समुधेत्वा पुरोदधे अमृतत्वाय जीवसे आकोतिमस्यावसे काममस्य समृद्ध्यै इन्द्रस्य युञ्जते धियः आकोतिम् देवीम् मनसः पुरोदधे यज्ञस्य माता सुहवा मे अस्तु यदिच्छामि मनसा स कामः विजयमेन धृतरे निविष्टम् सेनग्निरग्नीकुम् प्रत्येत्यन्यान् यत्र वाजीतनयो वीडुपाणिः सहस्रपाथा अक्षरा समेति आशानाम् पाशापालेभ्यः चतुर्भ्यो अमृतेभ्यः इदम् भोगस्याध्यक्षेभ्यः विधेम हविषा वयम् विश्वा आशामधुना सकम् सृजामि अनमीवा आपवोषधयो भवन्तो अलिङ्गमानामृतोऽभ्यस्यताम् अरुभेदाः पशवः सन्तु सर्वे अग्निः सोमो वरुणो मित्र इन्द्रः बृहस्पतिः सवितायः सहस्वी ओषा नो गोभिरवसा सरस्वती अष्टारूपाणि समनक्रियज्ञैः अष्टारूपाणि कथति सरस्वती ओषा भगवन् सविता नो ददातु बृहस्पतिर्गजन्द्रः सहस्रम् मित्रो दाता वरुणः सोमो अग्निः आनो भर भगविन्द्रद्युमन्तम् इते देष्णस्य धीमहि प्रवेके उर्वैव प्रथे कामो अस्मे तमापृणावसुमते वसूनाम् इमम् कामम् मन्दयावोभिरश्वैः चन्द्रोदराराधसा उप्रधस्त सुपर्यवो मतिभिस्तुभ्यम् विप्राः इन्द्रारवाहः कुशिकासो अक्रन् इन्द्रस्य तु वीर्याणि प्रवोचम् यानि चकार प्रथमानि वज्री आहन्नरिमपस्तदर्द प्रभक्षणा अभिनत्पर्वतानाम् आहन्नहिम् पर्वतेषु श्रियाणम् पृष्टास्मैव जग्गस्वर्यन्तदक्ष वाश्रा इव तेन वस्यन्तमानाः अञ्जः समुद्रमवजग्मुरापः विषायमानो वृणीत सोमम् त्रिकदृकेष्वविवत्सदस्य आसायकम् मघवादत्तवज्रम् अहन्नेनम् रथमजामहीनाम् यदिन्द्राहन् रथमजामहीनाम् आत्मादिनाममिनाः प्रोतमायाः आक्सूर्यम् जलयन्द्यामुषासम् कावीज्ञाशत्रोन्न किला विवित्से अहम् वृत्रम् वृत्रतरम् विपुंसम् इन्द्रो वज्रेण महदावधेन स्कन्धातुम् सीमकुलिशेनाविधृत्मा अहिश्रयतमुपभृत्प्रसिद्ध्याम् अयोध्येव दुर्मल आविजुह्वे महावीरम् तु विपाधमृदेशम् मातारीरस्य समृतिम् वधाना स्वगुम् मृदानाः विपिश इन्द्रशत्रुः विश्वो विहाया अरतिः वसुर्दते हस्ते दक्षिणे तरणिर्नशिश्वसत् श्वस्य जानशिश्वसत् विश्वस्मा इषुध्यते देवत्राहव्यमोहिषे विश्वस्मा इत्सुगते वारमृण्वति अग्निर्द्वाराभ्युण्वति उरुज्जिहानो अभिकाममीरयन् प्रपञ्चम् विश्वा भुवनानि पूर्वथा आकेतुना सुषमिद्धो यजिष्ठः कामन्नो अग्ने अभिहर्यनिग्रह विषाणो हव्यमृतेषु दोर्भ्यः आनो ऋलिम्बहुलान् कोमतीमिषम् निधेहि यक्षतमृतेषु भूषन् अश्विना यज्ञमागतम् दारुषस्तूदरकुंसला ऊषा रक्षतु नो रजिम् इमै यज्ञमश्विना वर्धयन्ता इमौ रजिञ्यजमानाय दत्तम् इमौ पशोन्दक्षताम् विश्वतो नः पूषानः पातु सुतमप्रयुच्छन् कृते महे सरस्वति सुभगे वाजुनीवति सत्यवाचे भरे मतिम् इदम् ते हव्यम् कृतवत्सरस्वति सत्यवाचे प्रभरे माहवीपुंसि इमानि ते दुरिता सौभगानि
तेषर्परकम् सुभगासस्याम यज्ञो राजो यज्ञईशे वसूनाम् यज्ञः सस्यानामुदसुक्षितीनाम् यज्ञविष्टः पूर्वदिक्तिम् दधातु यज्ञो ब्रह्मण्वागम् अप्येतु देवान् अयम् यज्ञो वर्धताम् गोभिरश्वैः इयम् वेजस्वहत्या सुवीराः इदम् बलिः दुष्यन्या इमम् यज्ञम् विश्वे अवन्तु देवाः भगदेव भगवागुम् वस्तु देवाः तेन वयम् भगवन्तः स्याम त्वन्द्वा भगसर्वरिज्यो हवीमि स नो भगमुदवेदा भवेह भगप्रणेतर्भगसत्यराधः भगेमान्धिनमुदवदन्नः भगप्रणो जनय गोभिरश्वैः भगप्रतिभन्तः स्याम शश्वतीः समा उपयन्ति लोकाः शश्वतीः समा उपयन्त्यापः इष्टम् पूर्वम् शश्वतीनागुम् समानागुम् शाश्वतेन अभिषेष्ट्वानन्तम् लोकम् परमारुरोह इयमेव साया प्रथमा व्योच्छत् सा रूपाणि कुरुते पञ्चदेवी हे सदा रूपैणस्तन्त्रमेतत् सनातनम् विदधुम् षण्मयोधम् अवान्यादिस्पन्दोऽन्विरतो धत्तोऽन्यान् नावपृज्याते जगमाते अन्तम् आगोयन्तोदवाहासो अद्य वृष्टिये विश्वे मरुतो जुगन्ति अयैयो अग्निर्मरुतः समिद्धः एतम् जुषध्वम् कमलो युवानः धारावरामरुतो धृष्णवोजसः मृगानभीमास्तविषेभिरोर्मिभिः अग्नयो न शुश्राणानुजीषिणः भ्रुविन्धमन्त उपगा अवृण्वत विचक्रमे कृद्देवः आवेधसम् नीलपृष्ठम् बृहन्तम् बृहस्पतिपुम् सुदने सारयद्धम् सारद्यो निन्दमहादीदिवापुंसम् हिरण्यवर्णमर्षपुं सवेम स हि शुतिश्वरात्रस्य शुञ्जोः हिरण्यवाशीर्षिरस्सु परुषाः बृहस्पतिः सस्वावेशरश्वाः पूरो सखिभ्यः सुतिङ्गरिष्ठः ओषड्गस्तवव्रते वयम् भविष्येम कदाचन स्तोकारस्तरिहस्पसि यास्ते पोषन्नाभो अन्तः समुद्रे हिरण्यवीरन्तरिक्षे चलन्ति याभिर्यासितोत्यागम् सूर्यस्य कामेन कृतश्रवरिच्छमानः अरण्यान्यरण्यान्यसौ या प्रेम नश्यसि तथार्गामन्न पृच्छसि तत्ताभीतिमविन्दती वृषारवायपदते यदुवावदिचित्सिकः आघाटीभिरिवधावयन् अरण्यानिर्महीयते उत कामनिवारन् उतो वेश्मेव दृश्यते उतो अरण्यानि सायम् शकटीरिवसर्जति कामङ्गैष आह्वयति दानमङ्गैष उपापथीत वसन्नरण्यान्यागुम् सायम् अग्नुक्षदिति मन्यते न वा अरण्यानि रहन्ति अन्यश्चेन्नाभिगच्छति स्वादोः फलस्य जग्धा यत्र कामम् निपद्यते आञ्जनगन्धीकुम् सुरभीम् बह्वन्नामकृषीवलाम् प्राहम् मृगाणाम् मातरम् अरण्यादीमशपुंसिषम् वार्ग्रहत्यायिषवसे प्रतनासाह्याय च इन्द्रत्वा वर्तयामसि सुब्रह्माणम् वीरवन्तम् बृहन्तम् उरुङ्गभीरम् पृथुवज्रमिन्द्र सुदर्शिमुग्रमभिमातिशाहम् अस्मभ्यम् चित्रम् वृषणकम् मयुङ्गाः क्षेत्रियैत्वा निर्रत्यैत्वा गृहोमुञ्चामि वरुणस्य पाशात् अनागसम् ब्रह्मणे त्वा करोमि शिवे ते द्यावा पृथिवी उभे इमे शन्ते अग्निः सहाभिरस्तु शन्द्यावा पृथिवी सहौषधीभिः शमन्तरिक्षकम् सावातेन ते शन्ते चतस्रः प्रदिशो भवन्तु या दैवीश्चतस्रः प्रदिशः पादपत्नीरभिसूर्यो विदष्टे यासान्त्वा जलसः पृथामि प्रयक्ष्मयेतु निर्वृतिम् पराजैः अनोतिलक्ष्माद्दुरिताजवर्ति गृहः पाशान्निर्वृत्यै चोदमोऽधि आहा अवर्तिमपि तत्स्योनम् अप्यभूद्भद्रे सुकृतस्य लोके सूर्यमृतम् तमसोऽग्राह्यायत देवा अमुञ्चन्न सदन्त्येन सह एवमहमिमम् क्षेत्रियाज्याभिषपुंसात् गृहोमुञ्चामि वरुणस्य पाशात् बृहस्पते युवमिन्द्रष्टवस्वः दिव्यस्येषाथे उदवार्थिकस्य धर्तकुम् प्रजिग्रस्तुवते कीरवेदित यूयम् वाचस्वस्तिभिः सुदानः देवायुषमिन्द्रमाजोहुवानाः विश्वावृतमभिजे रक्षमाणाः येन हता दीर्घमध्वानमायन् अनन्तमर्थमनिवर्त्स्यमानाः यत्ते सुजाते हिमवत्सुभेदनम्
अजोभोष्वन्तमानधृतोऽसि ततो नो देहिसि बले अदो गिरिभ्यो हरियत्प्रधामसि सकुं शोभमाना कन्येव शुभ्रे तान् त्वामुद्गरा हविषा वर्धयन्ति सानस्ति बले रहिमाभाजदेह पूर्वम् देवा अपरेणानुपश्यन् जन्मभिः जन्मान्यवरैः पराणि वेदानि देवायमस्मीति माम् अहमम् हित्वा शरीरम् तरसः परस्तात् प्राणापादो चक्षुश्रोत्रम् वाचम् मनसि संहृताम् हित्वा शरीरम् तरसः परस्तात् आभूतिम् भूतिम् वयमश्नवामहै इमा देवता उषसो या प्रथमाभ्योत्सन्न ता देव्यः कुर्वते पञ्चरूपा शश्वतीर्नावपृच्छन्ति नगमन्त्यन्तम् वसूनाम् त्वाधीतेन रुद्राणामूर्म्या आदित्यानाम् तेजसा विश्वेषाम् देवानाम् क्रतुना मरुतामेम्नाजुहोति स्वाहा अभिभूतिरहमागमम् इन्द्रसखा स्वायुधः आश्वासासु दुःशहः इदम् वर्चो अग्निना रक्तमागाद् यशो भर्गः सह वोचो बलम् च दीर्घायुत्वाय शतशारदाय प्रतिगृह्णामि महते वीर्याय आयुरसि विश्वायुरसि सर्वायुरसि सर्वमायुरसि सर्वम् महायुर्भूयात् सर्वमायुर्देशम् भोर्भुवः सुवः प्रत्युर्धर्मेणान्नादः प्रत्युर्धर्मेणान्नपतिः ब्रह्मक्षत्रज्ञः स्वाहा प्रजापतिः प्रणेता बृहस्पतिः पुरहेता यमः पन्थाः चन्द्रमाः पुनरसु स्वाहा अग्निरन्नादोन्नपतिः अन्नाद्यमस्मिन् यज्ञे यजमानाय ददातु स्वाहा सोमो राजा राजपतिः राज्यमस्मिन् यज्ञे यजमानाय ददातु स्वाहा वरुणः सम्राट् सम्राट्पतिः साम्राज्यमस्मिन् यज्ञे यजमानाय ददातु स्वाहा मित्रः क्षत्रम् क्षत्रपतिः क्षत्रमस्मिन् यज्ञे यजमानाय ददातु स्वाहा इन्द्रो बलम् बलपतिः बलमस्मिन् यज्ञे यजमानाय ददातु स्वाहा बृहस्पतिर्ब्रह्म ब्रह्मपतिः ब्रह्मास्मिन् यज्ञे यजमानाय ददातु स्वाहा सविता राष्ट्रकम् राष्ट्रपतिः राष्ट्रमस्मिन् यज्ञे यजमानाय ददातु स्वाहा पूषा विषाम् विष्पतिः विषमस्मिन् यज्ञे यजमानाय ददातु स्वाहा सरस्वती पुष्टिः पुष्टिपत्नी पुष्टिमस्मिन् यज्ञे यजमानाय ददातु स्वाहा अष्टापशूनाम् मिथुनानागम् रूपकृद्रूपपतिः रूपेणास्मिन् यज्ञे यजमानाय पशून् ददातु स्वाहा सतीम् बाह्यवतीशीतरुत्रः यः शिप्रवान् वृषभो योमतीनाम् योगोऽत्रभिद्वज्रभिर्जो हरिष्ठाः स इन्द्रचित्रागम् अभिगृह्य वाजान् आते सुष्मा वृषभरेतु पश्चात् ओत्करातधरागा पुरस्तात् आविश्वतो अभिसमे त्वर्वान् इन्द्रद्युम्नकम् सुवर्वर्धेत्यस्मे प्रोश्वस्मै पुरोरथम् इन्द्राय शोधमच्यत अभीके चिदुलोककृत सङ्गे समत्सुवृत्रः अस्माकम् बोधिचोदिता गभन्तामन्यकेशा ज्याका अधिहन्वसु इन्द्रम् भजपुंशुनासीरम् अस्मिन् यज्ञे हवामहे आवाजैरुपनोगमत् इन्द्राय शुनासीराय सुराजुहतनो हविः जुषताम् प्रतिमेधिरः प्रहव्याय शुतवन्त्यस्मै हर्यश्वाय भरता सलोषाः इन्द्रत्वभिर्ब्रह्मणा वा प्रधानः शुनासीरे हविरदन्तिषस्व अयः सुपर्णा उपसेतुरिन्द्रम् प्रियमेधार्षयो नाधमानाः अबद्धान्तमोर्ग्रहिपोर्भिचक्षुः मध्यस्मान्निहदेव बद्धान् बृहदिन्द्राय गायत मरुतो वृत्रहन्तमम् येन ज्योतिरजनयन्द्रतावृथः देवम् देवाय जाग्रवि कामिहैकाः कविमे पतङ्गाः आन्धाराः कुलिपरिमापतन्ति अनावृतैनान् प्रथमन्तु देवाः सौपर्णम् चक्षुस्वनुवा विदेय एवावन्दस्ववर्णम् गृहन्तम् नमस्याधीरमृतस्य गोपा सरः शर्मत्रिवरोधम् निजपुंसत् यूयम् वाजस्वस्तिभिः सदानः नागेषु पर्णमुपयत्पतन्तम् ऋतावेनन्तो अभ्यजक्षतत्वा हिरण्यपक्षम् वरुणस्य दूतम् यमस्य योनौ शकलम् भुरण्यम् शर्णो देवीरभिष्टजे
आपो भवन्तु पीतये शय्योरभिस्रवन्तु नः ईशानावार्याणाम् क्षयन्तेश्वर्षणीनाम् अपोयाचामि भेषजम् अप्सु मे सोमो अब्रवीत् अन्तर्विश्वानि भेषजा अग्निम् च विश्वशम्भुवम् आपश्च विश्वभेषजीः यदप्सुते सरस्वति गोष्वश्वेषु जन्मथो तेन मे वाजिनीमति मुखमन्थि सरस्वति या सरस्वती वैशम्भल्या तस्याम् मेरास्व तस्यास्ते भक्षीय तस्यास्ते भोजिष्ठभातो भोजास्म अहम् त्वदस्मि मनसि त्वमेतत् ममासि योनिस्तवयोनिरस्मि ममैव सन्वः हव्यान्यग्ने पुत्रः पित्रे लोकविज्जातवेदः इहैव सन्तत्र सन्तन्त्वाग्ने प्राणेन वाचा मनसा विकर्मि तिरोमासन्तमा जन्मा प्रहासीत् ज्योतिषा त्वा वैश्वानरेणोपरिष्ठे अयम् ते ज्योतिरृत्विजः यतो जातो अरोचथाः तञ्जानन्नग्न आरोह अथानो मध्यजारयिम् जाते अग्ने यज्ञिजाधनोस्तरे ह्यारोहात्मात्मानम् अच्छावसोनि कण्वन्नस्मे नव्यापुरोणि यज्ञो भूत्वा यज्ञमासीदस्वायोनिम् जातवेदो भुव आजायमानः सक्षजदेहि उपावरोह जातवेदः पुनस्त्वम् देवेभ्यो हव्यम् वहनः प्रजानन् आयुः प्रजातुम् रयिमस्मासु धेहि अजस्रोदीतिः नो दुरोणे अविन्द्रम् जो हवीमि भगवानमुग्रम् सर्कादधानमप्रतिष्ठुतपुंसवापुंसि भगुंहिष्ठो दीर्घिराजयज्ञिलो भवर्तत राजेनो विश्वासु तथा कृणोतु भद्री त्रिगद्विकेषु महिषो जगाशिरन्तु विशुष्मस्त्रवत् सोममपि भद्विष्णुना सुदैर्यथापशत सलीममालमहिकर्मकर्तवे महामुरम् सैरकुम् सश्चद्देवम् देवः सत्यमिन्दुकुम् सत्यमिन्द्रः विजर्जति सरमारुग्नमद्रेः अधिपाथः पूर्व्यकुम् सत्ययक्कः अग्रन्नयत्सुपद्यक्षराणाम् अच्छारणम् प्रथमाजानदीवात् विजर्गव्यकुम् सरमारुहपूर्वम् येनानुसन्मानुषे बोधते विड आये विश्वास्वमत्यानि चक्रुः कृण्वानासो अमृतत्वाय गातुम् त्वन्नृभिर्नृपते देवहूतौ घोरेण वृत्वा हर्यश्वः पुंसि त्वन्नितस्युञ्चुमुरिम् धुनिम् चास्वापयोदभीतने सुहन्तो ते पापाहि प्रत्तथा मन्ददुक्ता श्रुति ब्रह्ममावृषस्वोतगीर्भिः आदिस्तूर्यम् कृणिभिः यहि शत्रोगम् रभिगामिन्द्रतन्धि अग्ने बाधः समिमृतो नदस्व अपामी वा अपरक्षागुम् सिसेध अस्मात् समुद्राद्बृहतो दिवो नः अपाम् भूमानमुपरस्मृतेः यज्ञप्रतिष्ठतु मतो सुषेधा आत्मा वसोनि पुरुधा विशन्तो दीर्घमानिविगतमानाय कृण्वन् अथामृतेन च विदारमन्धि इन्द्रस्य नावद्वितनोतिशीलम् संवत्सरस्य प्रतिमानमेतत् अर्कस्य ज्योतिष्प्रतिदा सज्ज्येष्ठम् संवत्सरकुंशिलवत्सीरमेतत् इन्द्रस्य राधः प्रेतम् पुरुत्मना तदर्करूपम् विद्वानमेति दादशारे प्रतिष्ठतीर्पृषा अश्वानन्तो गद्यन्तो वाजयन्तः हवामहे त्वोपगन्तवाओ आभूषन्तस्त्वासु मनो नमायाम् वयमिन्द्रत्वासु न कुम्भुवेम वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षम् ब्रह्मासि त्वमेव प्रत्यक्षम् ब्रह्म वदिष्यामि ऋतम् वदिष्यामि सत्यम् वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्तिः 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 शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षम् ब्रह्मासि त्वामेव
यक्षम् ब्रह्मावादिशम् ऋतमवादिशम् सत्यमवादिशम् तन्मावीर तद्भक्तारमावीर आवीर्माम् आवीर्भक्तारम् ॐ शान्तिः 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 सहनावतु सहनौ भुनक्तु सह वीर्यम् करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 तच्छयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपदने दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वम् जिगातु वेगजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 नमो वाचे याचोदिताय चानुदिता तस्यै वाचे नमो नमो वाचे नमो वाचस्पतये नमर्षिभ्यो मन्त्रकृद्भ्यो मन्त्रपतिभ्यो मामृषयो मन्त्रकृतो मन्त्रपतयः परा दुर्मामृषीन् मन्त्रकृतो मन्त्रपतीन् पराणाम् वैश्वदेवीम् वाचमुद्दासकम् शिवामजस्कान् जुष्टान् देवेभ्यः शर्म मेद्यौ शर्म पृथिवी शर्म विश्वमिदम् जगत् शर्म चन्द्रश्च सूर्यश्च शर्म ब्रह्म प्रजापति भूतम् वदिष्ये भुवनम् वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यम् वदिष्ये तस्मादुपस्तरणम् मे प्रजादेव शूनाम् भोजादुपस्तरणमहम् प्रजादेव शूनाम् भोजा सम्प्राणापानो मृत्योर्मापादम् प्राणापानो वामाहाशिष्टम् मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि देवेभ्यो वाचमुद्दासकम् शुश्रूषेण्याम् मनुष्येभ्यस्तम् मा देवा वदन्तु शोभादि वितरो न वदन्तु ॐ शान्तिः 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 शन्नो वातः पवताम् मातरिश्वासन्नस्तपतु सूर्यः अहानिशम् भवन्तु नः शकुम् रात्रिः प्रतिधीयताम् शमुषा नोऽभ्युच्छदुषवादित्य उदेतु नः शिवानः शब्दमा भव सुमृडीका सरस्वती मा ते व्योमसन्दृशी निगारीवास्पसि वास्तु मद्वास्तुवन्तो भोजास्ममावास्तोश्चिक्स्मर्यवास्तु स भोजाद्योऽस्मान्वेष्टियम् च वयम् विष्मः प्रतिष्ठासि प्रतिष्ठावन्तो भोजास्ममा प्रतिष्ठायाश्चिक्स्मह्यप्रतिष्ठः स भोजाद्योऽस्मान्वेष्टियम् च वयम् विष्मः आवातवाहि भेषजम् विवातवाहि यद्रपः त्वगुं हि विश्वभेषजो देवानाम् दूतहीयसे द्वाभिकौ वातौ वातः सिन्धोरापरापतः दक्षम् मे अन्य आवातु परान्यो वातु यद्रपः यदतो वातते गृहे मृतस्य निधिर्हितः ततो नो देहि जीवसे ततो नो देहि भेषजम् ततो नो मह आवह वात आवातु भेषजम् शम्भोर्वयोर्भोर्नो हृदे प्रणवाजूपुंसितानुषत् इन्द्रस्य गृहोऽसितम् त्वा प्रपद्ये सकृस्साश्वः सहयम् मे अस्ति तेन भोः प्रपद्ये भुवः प्रपद्ये सुवः प्रपद्ये भोर्भुवः सुवः प्रपद्ये भागम् प्रपद्येनात्माम् देवताम् प्रपद्येष्माणमाखणम् प्रपद्ये प्रजापतेर्ब्रह्मकोशम् ब्रह्म प्रपद्य ॐ प्रपद्ये अन्तरिक्षम् उर्वन्तरम् बृहदग्नयः पर्वताश्चयया वाचस्वस्त्या स्वस्तिमान्तरा स्वस्त्या स्वस्तिमानसानि प्राणापानो मृत्योर्मापादम् प्राणापानो मामाहासिष्टम् मयि मेधाम् मयि प्रजाम् मयि अग्निस्तेजो दधातु मयि मेधाम् मयि प्रजाम् मयीन्द्र इन्द्रियम् दधातु मयि मेधाम् मयि प्रजाम् मयि सूर्यो भ्राजो दधातु
ऋक्विभिः परिवातमस्मानरिष्टेभिरश्विना सौभगेभिः तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उतद्यौः कयानश्चित्र आभवदूती सदा वृधः सखा कयाशतिष्ठया वृता कस्मासप्योवदानाम् अगुम्भिष्ठो मत्सगन्धसः दृढाधिकारुदेवसो अभीषुणः शतम्भवास्योतिभिः वयस्सु पर्णा उपसेतुरिन्द्रम् प्रियमेघाक्षयो नाथमानाः अपद्भान्तमोर्महिपोर्भिजक्षुर्ममौढस्मान्निधरेव बद्धान् शन्नो देवीरभिष्टय आपो भवन्तु पीतले शय्योरभिः सवद्गुणः ईशानाभार्याणाम् क्षयन्तीश्वरषणीनाम् अपोयाचामि भेषजम् सुमित्रा न आव ओषधयः सन्तु दुर्मित्रास्तस्मै भूया सूर्यो अस्मान् वेत्रियम् च वयन् विष्मः आपो यशिष्ठामयो भुवस्तान ऊर्जेर्धातना महेरणाय चक्षसे यो वः शिवतमो रसस्य भाजयते हरः उषतीरिव मातरः तस्मारङ्गमामभोजस्य क्षयाय जिन्वथा आपो जनयथासनः पृथिवी शान्ता सात्विना शान्ता सा मे शान्ता शुतकुं शमयतु अन्तरिक्षकुं शान्तम् तद्वाजुना शान्तम् तन्मे शान्तकुं शुतकुं शमयतु द्यौः शान्ता सादित्येन शान्ता सा मे शान्ता शुतकुं शमयतु पृथिवी शान्तिरन्तरिक्षकुं शान्तिर्द्यौः शान्तिर्दिशः शान्तिरवान्तरदिशाः शान्तिरग्निः शान्तिर्वायुः शान्तिरादित्यः शान्तिश्चन्द्रमाः शान्तिर्नक्षत्राणि शान्तिरावः शान्तिरोषधयः शान्तिर्वनस्पतयः शान्तिर्गौः शान्तिरदा शान्तिरश्वः शान्तिः पुरुषः शान्तिर्ब्रह्म शान्तिर्ब्राह्मणः शान्तिः शान्तिरेव शान्तिः शान्तिर्मे अस्तु शान्तिः तयाहकुं शान्त्या सर्वशान्त्या मह्यं विपदे चतुष्पदे शान्तिं करोमि शान्तिर्मे अस्तु शान्तिः देह श्रेष्ठक्रीष्टधृतिष्ठतपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानिमोत्तिष्ठन्तमनोत्तिष्ठन्तु मामोघश्रेष्ठक्रीष्टधृतिष्ठतपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मामाहाशिषुः उदायुषा स्वायुषो दोषधीनागुं रसेनोत्पर्जन्यस्य शुष्केणोदस्थाममृतागुम् अनो तच्चक्षद्देवहितं पुरस्तात् शुक्रमुच्चरत् पश्येम शरदः शतं जीवेम शरदः शतं नन्दाम शरदः शतं मोदाम शरदः शतं भवाम शरदः शतं शृणवाम शरदः शतं प्रब्रवाम शरदः शतमजीगास्याम शरदः शतं जोग्रसूर्यं दृशे यकुतगान् महार्णवात् विभ्राजमानस्सरिरस्य मध्यात् समाविशतो लोहिताक्षः सूर्यो विपश्चिन्मनसा पुनातु ब्रह्मणश्चोकन्यसि ब्रह्मण आनीस्थो ब्रह्मण आववनमसि दारितेजं पृथिवी ब्रह्मणा महीधारितमेनेन महदन्तरिक्षं दिवन्दाधार पृथिवी गुंसते भाय्यदहं वेद तदहं धारयामि मामद्वेदोऽधिविस्रसत् मेघामनीषेमाविशताकुं समीची भूतस्य भव्यस्यावरुद्धि सर्वमायुरयाणि सर्वमायुरयाणि आभिर्येर्भिर्जगतो न ऊनमाप्यायय हरिभो वर्धमानः यदा स्तोत्रभ्यो महिगोत्तरादृजासि भोजिष्ठभाजो अघते ब्रह्म प्रावादिष्मदन्नो मासीत् ॐ शान्तिः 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 हरिः ॐ। श्रीगुरुभ्यो नमः। अज्ञानाञ्जाह्नवीतीर्थं विद्यातीर्थं विवेकिनां सर्वेषां सुखदं तीर्थं भारतीतीर्थमाश्रये।
विद्याविनिरसम्पन्नं वीतरागं विवेकिनं वन्दे वेदान्ततत्त्वज्ञं विधुशेखरभारतीम्. ஆச்சாரியாளுடைய பாத கமலத்தில் சமர்ப்பணம் பண்ணிட்டு 2 வார்த்தை பேசுகிறேன். இந்த கார்த்திகை மாதத்தில் திராவிட தேசத்தில் அப்புறம் ஆந்திரா தேசத்துலேயும் கூட கிருத்திகா பாராயணம் அப்படின்னு சொல்கிறத எல்லா இடத்துலையும் எல்லாருமே அனுஷ்டிச்சுன்னு வந்துட்டுருக்கா. அதே மாதிரி ஸ்ருங்கேரியிலையும் இந்த வருஷம் கிருத்திகா பாராயணம் நடந்தது. அதுலேயும் விசேஷமாக துங்கபத்ரா புஷ்கரம் சமயத்தில் நம்ம ஸ்ருங்கேரி சாரதா பீடத்தில் எல்லா வேதம் படித்தவா எல்லாமே சேர்ந்து ஒரு சின்னதாக வேத பாராயணம் பண்ணணும் அப்படின்னு சொல்லி பிரார்த்தனை பண்ணிட்டோம். அதே மாதிரி நேத்திக்கும் இன்னைக்கும் எல்லாருமே வேத பண்டிதாளெல்லாம் சேர்ந்து 2ஆம் அஷ்டகத்தில் 5ஆம் பிரஷ்னமாக இருந்த பிராணோ ரக்ஷதி விஸ்வமேஜத் என்கிற பிரஷ்னமும் 2ஆம் அஷ்டகத்தில் 7ஆம் பிரஷ்னமாக இருந்த திரிவ்ரத் ஸ்தோமோ பவதி என்கிற பிரஷ்னமும் 1ஆம் அஷ்டகத்தில் 2ஆம் பிரஷ்னமாக இருந்த உத்தன்யமானமஸ்யா அமேத்யம் அந்த பிரஷ்னமும் கூட சொல்லி, அதுக்கப்புறம் லோகக்ஷேமார்த்தத்துக்காண்டி எல்லாரும் கூட சந்தோஷமாக இருக்கணும்னு சொல்லி கோஷசாந்தியை சொல்லி, இப்போ ஏன்னா கேட்டால் இந்த கொரோனாங்கிற ஒரு பெரிய மகா ரோகம் எல்லா இடத்துலையும் எல்லா ஜீவன்களுமே ரொம்ப கஷ்டப்பட்டுருக்கா. இந்த மாதிரி சமயத்தில் நம்ம இங்கே மனப்பூர்வகமாக ஆச்சாரியோட சந்நிதிலையும் அம்பாளுடைய சந்நிதிலையும் அதே மாதிரி இந்த துங்கா புஷ்கர சமயத்திலையும் எல்லாருக்கும் லோகக்ஷேமார்த்தத்துக்கும் காண்டி பிரார்த்தனை பண்ணி இதை வேதத்தையும் வேத மாதாவான காயத்ரியும் கூட எல்லாரையும் கூட சம்ரக்ஷணம் சொல்லி இந்த மூலமாக நாங்கள் எல்லாருமே கேட்டுக்கிறோம், பிரார்த்திச்சுக்கிறோம். मङ्गलं गुरुशङ्करा जय मङ्गलं गुरुशङ्करा शुभमङ्गलं गुरुशङ्करा मङ्गलं गुरुशङ्करा जय मङ्गलं गुरुशङ्करा शुभमङ्गलं गुरुशङ्करा ಎಂದಿಗೂ ಹರಿಯದ ಬಂಧದೊಳಿರುವೆನ ಸಂದೇಹಂ ಹರಿಸುತ್ತ ಎನ ಸಂದೇಹಂ ಹರಿಸುತ್ತ ಕುಂದದ ಬ್ರಹ್ಮಾನಂದದಿ ಬೆರೆಸಿದೆ ಕುಂದದ ಬ್ರಹ್ಮಾನಂದದಿ ಬೆರೆಸಿದೆ ಮಂಗಳಂ ಗುರುಶಂಕರ ಜಯ ಮಂಗಳಂ ಗುರುಶಂಕರ ಶುಭ ಮಂಗಳಂ ಗುರುಶಂಕರ ಕಾತರವಳಿಯುವ ರೀತಿಯನರಿಯದೆ ಭೀತಿಯಿಂ ತಪಿಸುವ ಭವಭೀತಿಯಿಂ ತಪಿಸುವ ಪಾತಕಿಯನು ಪರಮಾತ್ಮನ ಮಾಡಿದೆ ಪಾತಕಿಯನು ಪರಮಾತ್ಮನ ಮಾಡಿದೆ ಮಂಗಳಂ ಗುರುಶಂಕರ ಜಯ ಮಂಗಳಂ ಗುರುಶಂಕರ ಶುಭ ಮಂಗಳಂ ಗುರುಶಂಕರ ರೂಢಿಯೊಳಿರುವೆನ ಗೂಢವನರಿಯದೆ ನಾಡೆಲ್ಲ ಬಳಸಿದ ಈ ನಾಡೆಲ್ಲ ಬಳಸಿದ ಮೂಢನ ಪರಮಾರೂಢನ ಮಾಡಿದೆ ಮೂಢನ ಪರಮಾರೂಢನ ಮಾಡಿದೆ ಮಂಗಳಂ ಗುರುಶಂಕರ ಜಯ ಮಂಗಳಂ ಗುರುಶಂಕರ ಶುಭ ಮಂಗಳಂ ಗುರುಶಂಕರ ಕಾಮಸವರ್ಜಿತ ಕಾಮಿತದಾಯಕ ಸೋಮಶೇಖರ ನಿಭ
ಶಂಕರ ಜಯ ಮಂಗಳಂ ಗುರು ಶಂಕರ ಶುಭ ಮಂಗಳಂ ಗುರು ಶಂಕರ ಶುಭ ಮಂಗಳಂ ಗುರು ಶಂಕರ ಶುಭ ಮಂಗಳಂ ಗುರು ಶಂಕರ